ज्ञान की में आज आप सुन रहे हैं श्री राम रक्षा स्तोत्र। अस्ते श्री राम रक्षा स्तोत्र मंत्रस्य पूज्य कौशिक ऋषि ते सीता रामचंद्र देवता अनुष्टुप छन्दः सीता शक्त ही श्रीराम हनुमान कीलकम् श्री सीता रामचंद्र प्रत्यर्थ जपै विनियोगः ध्यायेदजानुबाहुं धृतशरधनुषं वज्रपद्मासनस्थं पीतं वासुवसानं नवकमलदलस्पर्धिनेत्रं प्रसन्नं वामाङ्गकारुणसीता मुखकमलमलिल्लोचनं नीरभं नानालङ्कारदीप्तं ददतमुरुजटामण्डनं रामचन्द्रम् जिह्वामवेद्यनिधिः पातु कण्ठं भरतवन्दितः स्कन्धौ दिव्यायुधपातु भुजौ भगनेशकारमुखः करौ सीतपतिपातु रथमजामज्जगनयैर्जितमध्यम पातु हरध्वंसिनाभिं जाम्बयवद आश्रयः सुग्रीवेशः कटिपातु सकृतिः हनुमत्प्रभुः उरु उत्तम रघुत्तम पातु रक्तकुलविनाशकृतः जानुनि सेतुकृत पातु जङ्घे दशमुखान्तकः पादौ विभीषण शिरपातु रामौ अखिलवं वपुः एतां रामबलोपेतां रक्षां यः सुकृति पठेत् सचिरायुसुखिपुत्रिविजयी विनय भवेत् पातालभूतलव्योमचारिणश्छत्रचारिणः न द्रष्टुमपि शक्तास्तैरक्षितं रामनामभिः रामेति रामभद्रेति रामचन्द्रेति वा स्मरणा नरो न लिप्यते पापविमुक्तिं मुक्तिं च विन्दते जगज्जेत्रिकं मन्त्रेण रामनाम्ना अभिरक्षितम् यकण्ठे धारयेत्तस्य करस्था सर्वसिद्धये वज्रपञ्जरनामेदं यो रामकवचं स्मरेत् अव्याहताज्ञ सर्वत्र लभते जयमङ्गलम् आदिष्ट वा अन्यथा स्वप्ने राम रक्षामि मां हरः तथा लिखितवान् प्रातः प्रबुद्धौ बुद्धकौशिकः आरामः कल्पवृक्षाणामभिरामः सकलपदाम् अभिरामस्त्रिलोकानां रामः श्रीमान् कनाप्रभः तरुणौ रूपसम्पन्नौ सुकुमारौ महाबलौ पुण्डरीकविशालाक्षौ श्रीकृष्णादिनाम्बरौ फलमूलशिनौ दान्तौ तापसौ ब्रह्मचारिणौ पुत्रौ दशरथस्यैतौ भ्रातरौ रामलक्ष्मणौ शरण्यौ सर्वसत्त्वानां श्रेष्ठौ सर्वधनुष्मताम् रक्षः कुलनिहन्तारौ त्रायेतां नो रघुत्तमौ आतसज्जधनुषा विशुस्पशः वक्षय रघुनिषङ्गसङ्गिनौ रक्षणाय मम राम लक्ष्मण वक्रतपति सदैव गच्छताम् सन्नद्धं कवच खड्ग चापबाणधरौ युवः गच्छन् मनोरथोऽस्माकं रामः पातु स लक्ष्मणः रामौ दशरथैः लक्ष्मण अनुचरौ बलिः काकुतस्थः पुरुषः पूर्णः कौसल्ययौ रघुवत्तमः वेदान्तवेद्यौ यज्ञेश पुराणपुरुषोत्तमः जानकीवल्लभः श्रीमान् प्रमेय पराक्रमः इत्येतानि जपे नित्यं भक्तं श्रद्धान्वितः अश्वमेधादिकं पुण्यं सम्प्राप्नोति न संशयः रामं दूर्वादलश्यामं पद्माक्षं पीतवाससं सुवन्ति नामभिधर्यवेन स संसारिणौ नरः रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरम् काकुतस्थं करुणार्णव इवं गुणनिधं विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसन्धं
दशरथनयं श्यामलं शान्तिमूर्तिं वन्दे लोकभिरामं लघुकुलतिलकं राघवं रावणारिणम् रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीताय पतये नमः। श्रीराम राम रघुनन्दनं राम राम श्रीराम भरताग्रज राम राम श्रीराम रणकर्कश राम राम श्रीराम शरणं भव राम राम श्रीरामचन्द्रौ मनसा स्मरामि श्रीरामचन्द्रचरणौ वचसा गृह्णामि श्रीरामचन्द्रौ शिरसा नमामि श्रीरामचन्द्रौ शरणं प्रपद्ये माता रामौ मत्पिता रामं चन्द्रः स्वामी रामौ मत्सखा रामचन्द्रः सर्वस्वमेव रामचन्द्रो दयालुः न अन्यजाने न एव जाने न जानै दक्षिणै लक्ष्मणौ यस्य वामै सुजनकात्मजा पुरतौ मारुतिरस्ते तं वन्दे रघुनन्दनं लोकाभिरामं रणरन्ध्र धीरं राजीवनेत्रं रघुवंश नाथं कारुण्यरूपं करुणाकरतं श्रीरामचन्द्रं शरणं प्रपद्ये मनोज इवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठम् वात आत्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये पूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कवितशाखां वन्दे वाल्मीकिकोकिलम् आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् भर्जनं भवबीजनाम अर्जनं सुखसम्पदां सर्जनं यमदूतानां राम रामेति गर्जनं रामौ राजमणिः सदा विद्यते रामं रमेशं भजे रामेण विहता निशाचरचौ रामाय तस्मै नमः रामानन अस्ति परायणं परतरं रामस्य दासोऽस्म्यहम् रामस्य दासोऽस्म्यहम् अहम् रामे चित्लय सदा भवतु मे भो राम मम उद्धारम् राम रामेति रामेति रमे रामे मनोरमये सहस्रनाम तत्तुल्यं राम नाम वरानने इति श्रीबुद्धकौशिकविरचितं श्रीराम रक्ष स्तोत्रम् सम्पूर्णम् श्रीसीतारामचन्द्रार्पणमस्तु। जय श्रीराम।